नमस्ते शरण्ये शिवे सानुकम्पे, नमस्ते जगद्व्यापिके विश्वरूपे। नमस्ते जगद्वन्द्य पदारविन्दे, नमस्ते जगत्तारिणि त्राहि दुर्गे। नमस्ते जगच्चिन्त्यमानस्वरूपे, नमस्ते महायोगिनि ज्ञानरूपे। नमस्ते नमस्ते सदानन्दरूपे, नमस्ते जगत्तारिणि त्राहि दुर्गे। अनाथस्य दीनस्य तृष्णातुरस्य भयार्तस्य भीतस्य वधस्य जन्तोः त्वमेका गतिर्देवि निस्तारकर्त्री, नमस्ते जगत्तारिणि त्राहि दुर्गे। अरण्ये रणे दारुणे शत्रुमध्ये नळे सागरे प्रान्तरे राजगेहे त्वमेका गतिर्देवि निस्तारनौका, नमस्ते जगत्तारिणि त्राहि दुर्गे। अपार महादुस्तरेऽत्यन्त घोरे विपत्सागरे मज्जतां देहभाजम् त्वमेका गतिर्देवि निस्तारहेतु, नमस्ते जगत्तारिणि त्राहि दुर्गे। नमश्चण्डिके चण्ड दुर्दण्डलीला समुत्खण्डिता खण्डित शेषशत्रो त्वमेका गतिर्देवि निस्तारहेतु, नमस्ते जगत्तारिणि त्राहि दुर्गे। नमश्चण्डिके चण्ड दुर्दण्डलीला समुत्खण्डिता खण्डित शेषशत्रो त्वमेका गतिर्देवि निस्तारबीजं, नमस्ते जगत्तारिणि त्राहि दुर्गे। त्वमेव भगवावधत्ता सत्यवादिना न जातदित्तक्रोधनात् क्रोधनिष्ठा इडा पिङ्गळा त्वं सुषुम्ना च नाडी, नमस्ते जगत्तारिणि त्राहि दुर्गे। नमो देवि दुर्गे शिवे भीमनादि सरस्वत्यरुन्धत्यमोघस्वरूपे विभूतैः सच्चिकालरात्रिः सती त्वं, नमस्ते जगत्तारिणि त्राहि दुर्गे। गराणमसि पुसुराणं सिद्धिविद्याधारणं मुनिमनोजपशूनां दस्युभिस्त्रासितयनं स्त्रासितानां नृपतिगृहगतानां व्याधिभिः पीडितानां त्वमसि शरणमेको देवि दुर्गे प्रसीद। इदं स्तोत्रं मया प्रोक्तं मापदुद्धारहेतुकम् त्रिसन्ध्यं मेकसन्ध्यं वा पठनात् घोरसङ्कटा मुच्यते तत्र सन्देहो भुवि स्वर्गे रसातले। सर्वं वा श्लोकमेकं वा यः पठेद्भक्तिमान् सदा स सर्वदुष्कृतं त्यक्त्वा प्राप्नोति परमं पदम्। पठनादस्य देवेशि किं न सिद्ध्यति भूतले। स्तवराजमिदं देवि सङ्क्षेपात् कथितं मया। इति श्रीसिद्धेश्वरीतन्त्रे उमामहेश्वरसंवादे वासन्तीदेव्याः दुर्गापदोद्धारस्तोत्रं सम्पूर्णम्।